श्रीनारदकृतं गणपतिस्तोत्रम्। नारद उवाच। भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच। भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच। भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं
सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः। नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा। पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः। नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा। पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः
पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा
इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं
विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता
परमानंद परमा पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम् नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम् नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्
परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम् नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम् नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः
नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्द परमा पार्वती नन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं
यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना मुक्तिदा शुभदा श्रीदा श्रीधरस्मरणे रता परमानन्दपरमा पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोऽस्तु ते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्परा हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचना
मुक्तिदा शुभदा श्रीदा श्रीधर स्मरणे रता परमानंद परमा पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेशा जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठका ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधि विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठेन्नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत्तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरिः पदम् श्रीनारद पंचरात्रे ज्ञानामृतसारे प्रथमैकरात्रे गणपतिस्तोत्रम् श्रीगणेशार्पणमस्तु। ओं गं गणपतये नमः।